अथ भूषणसारे भावप्रत्यार्थनिर्णयः। अत्र मूलं भावप्रत्यार्थमाह। कृत्तद्धितसमासेभ्यो मतभेदनिबन्धनं त्वतलोरर्थकथनं टीकायां हरिणा कृतम्। हरिणा टीकायां कृत्तद्धितसमासेभ्यः मतभेदनिबन्धनं त्वतलोरर्थकथनं कृतम्। भूषणसारकारः वदति, कृत्तद्धितसमासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन अन्यत्र रूट्यभिन्नरूप अव्यभिजितसम्बन्धेभ्यः इति वार्तिकवचनमिति मीमांसकादीनां भ्रमम् अपाकुर्वन्नाह टीकायामिति। मीमांसकाः एकं वाक्यं भ्रमेण दृष्टवन्तः। तत्र तेषां भ्रमः। वाक्यं किं? कृत्तद्धितसमासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन अन्यत्र रूट्यभिन्नरूप अव्यभिजितसम्बन्धेभ्यः इति। एतद् वाक्यं वार्तिकमिति तेषां भ्रमः। दर्शने एवं अवगन्तुं शक्यते। यतः गद्यरूपमिदं। मीमांसकाः चिन्तितवन्तः वाक्यपदीये भर्तृहरिः वदति व्याकरणविषयान्, परन्तु वाक्यपदीये सर्वं पद्यं भवति, कारिका भवति, एतत्तु गद्यं भवति। अतः ते चिन्तितवन्तः केचित् प्रामाण्येन एतद् वाक्यं स्वीकुर्वन्ति। भर्तृहरेः अपि मतं सर्वैरपि स्वीक्रियते। गद्यं दृष्ट्वा ते चिन्तितवन्तः वार्तिककारस्य मतं स्यादिति। वस्तुतः वार्तिककारस्य वाक्यं नास्ति, वाक्यपदीयकारस्य भर्तृहरेः वाक्यं। परन्तु वाक्यपदीयेन महाभाष्यस्य टीका कृता। त्रिपदी नाम टीका। एवञ्च वाक्यपदीयस्य कारिकायां न, परन्तु महाभाष्यस्य व्याख्याने एवम् एतद् वाक्यं। तेषां मतं तिरस्कर्तुम् अपाकर्तुं भूषणसारकारः वदति, कृत्तद्धितसमासेभ्यो मतभेदनिबन्धनं त्वतलोरु अर्थकथनं हरिणा कृतम्। भर्तृहरिणा महाभाष्यटीकायाम् एवम् उक्तं। महाभाष्यटीका त्रिपदी इत्यपि उच्यते, भाष्यदीपिका इत्यपि कैश्चिदुच्यते। त्वतलोः इत्युक्ते तस्य भावस्त्वतलौ इति सूत्रेण तत्सप्रत्ययौ त्वतलौ विहितौ। त्वतलोः इति तत्र न केवलं त्वप्रत्ययस्य तल्प्रत्ययस्य च ग्रहणं, परन्तु त्वतलोः इति उपलक्षणम्। अर्थात् भावार्थे ये तत्सप्रत्ययाः विहिताः तेषां सर्वेषामपि ग्रहणम्। अतः मानोज्ञकं, मनोज्ञस्य भावः मानोज्ञकं वुञ्वृत्त्ययः, चतुरस्य भावः चातुर्यं षण्वृत्त्ययः। एतादृशानां सर्वेषां भावार्थप्रत्ययानां बोधनाय तत्र त्वतलोः इत्युक्तं। समुदायात् एकस्य
अंशस्य ग्रहणे सति समुदायस्य सम्पूर्णस्यापि ग्रहणं भवति। एवम् एकस्य समुदायस्य बोधनाय समुदाय अन्तर्गतस्य एकस्य वा द्वयोः वा ग्रहणेन साध्यते तर्हि तत्र उपलक्षणमिति वयं वदामः। अत्र त्वप्रत्ययः भावार्थे तल्प्रत्ययः भावार्थे एवम् अन्ये ये प्रत्ययाः भवन्ति शञ्य उञ् इत्यादयः तेषामपि ग्रहणं भवति इति ज्ञातव्यम्। इदानीं समासादौ शक्तिः कल्प्यते। समासादौ कल्प्यमाना शक्तिः राजादिसम्बन्धविशिष्टे कल्प्यते इत्युक्तं। समासे शक्तिः राजपुरुषः इत्यत्र राज्ञः पुरुषः इति वाक्यं भवति, परन्तु समासे शक्तिः विशिष्टार्थे स्वीक्रियते। राजादिसम्बन्धविशिष्टे शक्तिः कल्प्यते। शक्तिः अवयवगत पदार्थस्य शक्तेः पदस्य शक्तेः भिन्नः। अवयवगतानां पदानां याः शक्तेः ताभ्यः भिन्ना एका शक्तिः समासस्य इति स्वीक्रियते। एवञ्च तदुत्तरं भावप्रत्ययः भवति तर्हि अर्थः कः स्यात्? राजपुरुषत्वम् अथवा राजपुरुषता इत्युच्यते तर्हि कः अर्थः तस्य? तदुत्तरभावप्रत्ययः समासोत्तरभावप्रत्ययः सम्बन्धं वदति। एवञ्च सम्बन्धः अर्थः समासात् प्रयुज्यमानस्य राजपुरुष इत्यादि समासेभ्यः प्रयुज्यमानस्य भावप्रत्ययस्य सम्बन्धः अर्थः। एतदपि भेदः संसर्गः उभयं वेत्युक्तेषु पक्षेषु भेदपक्षे न सम्भवति इत्यतः मतभेदेन इति। मतभेदेन तदर्थकथनम् अर्थात् सर्वत्र एवमिति नास्ति, तत्रापि मतभेदः अस्ति इति। पक्षभेदः न अस्ति, पक्षभेदः अस्ति। तत्र समासे भेदः अपि भवति, संसर्गः अपि भवति, अर्थः उभयमपि भवति। तेषु पक्षेषु कस्य स्वीकारः? तत्र भावः इत्युक्ते प्रकृतिजन्यबोधे प्रकारो भावः इति कौमुद्यां भट्टोजिदीक्षितः। भेदः संसर्गः उभयं चेरि व्यवस्थितेः भेदपक्षे राजपुरुषादि समासजन्यबोधे सम्बन्धस्य प्रकारतया अभानात् राजपुरुषत्वम् इत्यत्र त्वप्रत्ययस्य भेद एव अर्थ अन्वयः। राजपुरुषः इत्यत्र अभेदेन अन्वयः नास्ति। राजासौ पुरुषश्चेत् तर्हि अभेदेन अन्वयः भवति। राज्ञः पुरुषः इत्यर्थस्तर्हि तत्र अभेदेन अन्वयः न सम्भवति, तत्र भेदः एव अर्थः। एतादृशः अर्थः त्वप्रत्ययस्य राजपुरुषत्वम् इत्यत्र। एवं राजपुरुषत्वम् औपगवत्वं पक्तृत्वमित्यादौ स्वस्वामिभावः अपत्यापत्यवत् सम्बन्धः क्रियाकारकभावसम्बन्धः इति अन्वयबोधः। कृत्यर्थसमासेभ्यः इत्युक्तं प्रथमं समासस्य विषये उक्तं, परन्तु
कृदन्तस्यापि विषये वक्तव्यमस्ति, तद्धितान्तस्यापि विषये वक्तव्यमस्ति। एवञ्च कृदन्तानां तद्धितान्तानां समासानां च विषये उच्यते। तेभ्यः परस्य भावप्रत्ययस्य अर्थः सम्बन्धः। तत्र एकैकस्य विचारः। इदानीं समासस्य राजपुरुषत्वम् इत्युक्तम्। तस्य औपगवत्वम्, उपगोः अपत्यम् औपगवः, तस्य भावः औपगवत्वं। पुनः पक्तृत्वं, पचति इति पक्ता, तत्र तृच्प्रत्ययस्य कर्ता अर्थः। पुनः एतेषां विषये चिन्तयामः, कः सम्बन्धः राजपुरुषः इत्यत्र। तत्र त्वप् प्रत्यययोगे राजपुरुषत्वं किं स्वस्वामिभावः। पुनः औपगवत्वम् इति किम् अपत्यवत् सम्बन्धः। उपगोः अपत्यम् औपगवः, एवञ्च उपगोः औपगवस्य च सम्बन्धः। उपगुः अपत्यवान्, औपगवः अपत्यम्, एवञ्च अपत्यस्य अपत्यवतश्च सम्बन्धः। तत्र पक्तृत्वमित्यत्र तृप्रत्ययस्य अर्थः कर्तृकारकम्, एवञ्च पचुधातोः क्रिया अर्थः क्रियाकारकभावसम्बन्धः। तत्र अर्थः त्वप्रत्ययस्य एवं स्वीकर्तव्यः। औपगवादौ अव्यभिचलितसम्बन्धे तु अर्थान्तरवृत्तिः तद्धितः उदाहार्यः। अव्यचलितसम्बन्धे तु एवं भवति, अर्थान्तरवृत्तिः तद्धितः अपि उपादेयः अस्ति। एवं तद्विषये वक्तव्यम्। तत्र विचारयामः, दामोदरत्वं कृष्णसर्पत्वम् इत्यादौ जातिविशेषबोधादाः अन्यत्र इति। अन्यत्र इत्युक्ते औपगवादौ अव्यभिरितसम्बन्धः अस्ति। तत्र पुनः कृष्णसर्पः दामोदरः इत्यादौ रूढिः अस्ति। रूढेः कथं दामोदरत्वमित्यादौ जातिविशेषपुरस्कारेण बोधानुभवः। दामोदरः इति कृष्णस्य नाम। तत्र दामोदरः इत्युक्ते एकस्यैव अर्थबोधः, एवञ्च रूढ्या एव बोधः। रूढ्या बोधः दामोदर इत्यत्र, अत एव कृष्ण इत्येव अर्थबोधः। न तु यस्य कस्यापि उदरे दाम अस्ति तस्य न बोधः, रूढिः अस्ति। दामोदरत्वमिति जातिविशेषपुरस्कारेण अर्थबोधः। पुनः कृष्णसर्पः, कृष्णश्चासौ सर्पश्च,
कृष्णसर्पः। कृष्णसर्प इति कृष्णवर्णस्य सर्वस्यापि सर्पस्य प्रतिपादनं नास्ति, बोधनं नास्ति, परन्तु जातिविशेषस्य एवञ्च एकस्य जातिविशेषस्य नाम कृष्णसर्पः इति। तद्वत् गौरखरः, गौरश्चासु खरश्च इति विग्रहः, परन्तु कश्चन खरः गर्दभः गौरवर्णः दृश्यते तर्हि तस्य नाम नास्ति गौरखरः इति, परन्तु जातिविशेषः गौरखरः। रूढेः अभिन्नरूपात् अव्यभिजसम्बन्धेभ्यः च अन्यत्र एवं अर्थभेदः एवञ्च रूढिः अत्र उक्ता। द्वितीयं यथा शुक्लत्वम् इत्युक्ते शुक्लः इति वर्णः गुणः भवति। शुक्लवान् इत्यर्थे मधुपः, गुणवचनेभ्यो मधुपो लुगिष्टः इति मधुपः प्रत्ययस्य लुकि कृते शुक्लः कृष्णः इत्यादि प्रयोगः। मधुप् तदस्यास्त्यस्मिन् इति सूत्रेण तदस्यास्त्यस्मिन् इति मधुप् इति मधुपो विधानं। तत्र मधुप्रत्ययस्य लुक् भवति। एवञ्च तस्य लुप्तत्वात् तत्सिद्धान्तत्वम् अस्ति। एवमपि घटः शुक्लः इति अभेदप्रत्ययः, घटः शुक्लः इति अभेदप्रत्ययः। पूर्वं यदुक्तं तत्र सर्वत्रापि भेदेन बोधः, अभेदः नास्ति, भेदः। अत्र तु घटः शुक्लः इत्यत्र अभेदः एवञ्च प्रकारत्वेन गुणस्यैव भानं, प्रकारत्वेन गुणस्यैव भानम् अत्र। तत् विषये तत्र अभेदेनैव बोधात् एवं ब्राह्मणत्वम् इत्यत्र त्वप्रत्ययार्थः जातिरेव। अयं ब्राह्मण इत्यत्र अयंपदवाच्य देहपिण्डस्य ब्राह्मणपदवाच्य ब्राह्मणत्वस्य च अभेदेन अन्वयः। एवं अयं ब्राह्मणः खडः शुक्लः इत्यादौ अभेदप्रत्ययः अस्ति। एवं भेदः एकत्र सम्बन्धः, स एव सम्बन्धः त्वतलोः तथा अन्येषामपि अर्थः भवति, वाच्यः भवति। स च सम्बन्धः क्वचित् भेदः क्वचित् अभेदः क्वचित् उभयमपि भवति।
तृतीये सतो भावः सत्तेति। सतः भावः सत्ता। असुधातोः शत्रुप्रत्ययः। सन् शत्रुवन्तन् रूपम्। सत्ता इति भवति। सत्ता इत्यस्य कः अर्थः? सत्ता नाम तत्र जातावेव प्रत्ययः शत्रुप्रत्ययार्थकर्तरि सत्तायाः प्रकारतया भासमानत्वात् तदुत्तरभावप्रत्ययेनापि जातिरेव अभिधीयते। जातिः अभिधीयते अत्र सत्ता इत्यत्रापि। इदानीं कृदन्तशब्दः सत्, नपुंसकलिङ्गे सत्, पुंलिङ्गे सन्, ततः एवञ्च कृदन्तात् तत्र तल् प्रत्ययः सत्ता इत्यत्र, सत्वम् इत्यत्र त्वप्रत्ययः। तादृशरीत्या सत्ता इति तलन्तं भवति तर्हि तत्र कः अर्थः? एवञ्च जातावेव प्रत्ययः, प्रत्ययस्य तल्प्रत्ययस्य अर्थः जातिरेव। त्रिविधः सम्बन्धः अत्र प्रदर्शितः। भेदसम्बन्धः, अभेदसम्बन्धः, उभयसम्बन्धः। अनन्तरं भूषणसारः दण्डीत्यादौ प्रकृत्यर्थविशिष्टद्रव्यमात्रवाचकता तद्धितस्येति वदन्तं मीमांसकमन्यं प्रत्याह अत्रार्थजरतीयं स्यात् दर्शनान्तरगामिनां सिद्धान्ते तु स्थितं पक्षद्वयं त्वादिषु तच्छृणु। अत्र भावप्रत्ययविषये तथा हि दामोदरत्वं खडत्वमित्यादौ भावप्रत्ययस्य सम्बन्ध अनभिधायकत्वेन मीमांसकानां दण्डित्वम् इत्यादिषु अपि तदभिधानं न स्यात्। प्रकृतिजन्यबोधे प्रकारः प्रकृत्यर्थसंवेदो हि तदुत्तरभावप्रत्ययेन अभिधीयते। अन्यथा खडत्वमित्यादौ द्रव्यत्वादेः दण्डित्वमित्यादौ दण्डादेश्च तदुत्तरभावप्रत्ययवाच्यतापत्तेः न च तन्मते दण्डीत्यादिबोधे सम्बन्धः प्रकारः। यत्तु यदा समवेतोऽत्र वाच्यो नास्ति गुणो अपरः तदा गत्यन्तराभावात् सम्बन्धो वाच्य आश्रितः इति। तन्न इनादेः सम्बन्धावाचकत्वेन उपपत्तौ अगत्यभावात् प्रपञ्चितं चेतद् आदावेव वैयाकरणभूषणे। ननु तवापीदं वैषम्यं कथम् इत्यत आह सिद्धान्ते त्विति जायन्त इति वक्ष्यमाण शेषेण अन्वितम्। सिद्धान्ते प्रकृतिजन्यबोधे प्रकारे त्वादयो जायन्ते इत्यर्थः। प्रकृतिजन्यबोधे प्रकारे इत्यत्र पक्षद्वयं स्थितम् इति योजना। प्रत्ययानां प्रकृत्यर्थान्य स्वार्थबोधकत्वमस्ति। एवं भावप्रत्ययविषये उच्यते दामोदरं खडत्वमित्यादौ सम्बन्धाभिधायकत्वं नास्ति।
तत्र जात्यभिधायकत्वमेव अस्ति। प्रकृतिजन्यबोधे प्रकारः प्रकृत्यर्थसमवेतः स एव भावप्रत्ययेन उत्तरभावप्रत्ययेन अभिधीयते। अन्यथा खडत्वम् इत्यादौ द्रव्यत्वादेः बोधः स्यात्, परन्तु एवं नास्ति। खडत्वम् इत्यादौ द्रव्यत्वादेः बोधः नास्ति, खडजादेरेव बोधः। दण्डी इत्यत्र दिव्यमात्रवाचकत्वम् इति मीमांसकाः वदन्ति। तत्र एवं तर्हि दण्डी इत्यत्र दण्डयुक्तपुरुषः दण्डी भवति। एवञ्च कथम् अर्थः स्वीकर्तुं शक्यते? दण्डस्य नास्ति, दण्डवतः एव तत्र, एवं तत्रैव अन्वयः स्वीकर्तव्यः। यदा स्वसमवेतोऽत्र वाक्यो नास्ति गुणः अपरः, तदा गत्यन्तराभावात् सम्बन्धः वाच्यः इति मीमांसकाः। एवञ्च तस्य इदानीं खण्डनमपि भवति। इनादेः सम्बन्ध अवाचकत्वेन उपपत्तौ अगत्यभावात्, गत्यभावात् एवं सम्बन्धः वाच्यः इति मीमांसकाः वदन्ति। परन्तु इनादेः सम्बन्ध अवाचकत्वमेव अस्ति, सम्बन्धवाचकत्वं नास्ति। एवञ्च तत्र तादृश सम्बन्ध अवाचकत्वेन उपपत्तिरस्ति इति गत्यभावः नास्ति इत्यादि वैयाकरणभूषणे विस्तरेण प्रपञ्चितमस्ति। इदानीं वैयाकरणानां तत्र क्लेशः अस्ति वा? ननु तवारीदं वैषम्यम् इति आक्षेपः चेत् तद् उच्यते सिद्धान्ते तु इति। सिद्धान्ते तु स्थितं पक्षद्वयं त्वादिषु। सिद्धान्ते अग्रे एवं भविष्यति, तत्र जायन्ते इति वक्ष्यते, वक्ष्यमाणशेषेण इति तत्र योजनीयम्। सिद्धान्ते अस्माकं सिद्धान्तः प्रकृतिजन्यबोधे प्रकारे त्वादयो जायन्ते। प्रकृतिजन्यबोधे, प्रकृतिजन्यबोधः प्रकृत्यर्थः, प्रकृत्यर्थबोधे प्रकारार्थे त्वादयः जायन्ते। तत्र प्रकृतिजन्यबोधे प्रकारः इत्यत्र पक्षद्वयमस्ति। प्रकृतिजन्यबोधे प्रकारः त्वप्रत्ययेन त्वादिप्रत्ययैः, एवञ्च त्वादिप्रत्ययाः प्रकारार्थे जायन्ते
प्रकृतिजन्यबोधे प्रकृत्यर्थे त्वादिप्रत्ययार्थाः अन्वयन्ति प्रकारत्वेन इति आशयः। पुनः विशेषेण तत्र व्याख्यानं भविष्यति।